अष्टोत्तरशतनामावलिः। ॐ अरुणाय नमः। ॐ शरण्याय नमः। ॐ करुणारससिन्धवे नमः। ॐ असमानबलाय नमः। ॐ आर्तरक्षकाय नमः। ॐ आदित्याय नमः। ॐ आदिभूताय नमः। ॐ अखिलागमवेदिने नमः। ॐ अच्युताय नमः। ॐ अखिलज्ञाय नमः। ॐ अनन्ताय नमः। ॐ इनाय नमः। ॐ विश्वरूपाय नमः। ॐ इज्याय नमः। ॐ इन्द्राय नमः। ॐ भानवे नमः। ॐ इन्दिरामन्दिराप्ताय नमः। ॐ वन्दनीयाय नमः। ॐ ईशाय नमः। ॐ सुप्रसन्नाय नमः। ॐ सुशीलाय नमः। ॐ सुवर्चसे नमः। ॐ वसुप्रदाय नमः। ॐ वसवे नमः। ॐ वासुदेवाय नमः। ॐ उज्ज्वलाय नमः। ॐ उग्ररूपाय नमः। ॐ ऊर्ध्वगाय नमः। ॐ विवस्वते नमः। ॐ बुध्यते नमः। ॐ किरणजालाय नमः। ॐ हृषीकेशाय नमः। ॐ ऊर्जस्वलाय नमः। ॐ वीराय नमः। ॐ निर्जराय नमः। ॐ जयाय नमः। ॐ ऊरुद्वयाभावरूपयुक्तसारथये नमः। ॐ ऋषिवन्द्याय नमः। ॐ ऋग्घन्त्रे नमः। ॐ वृक्षचक्रचराय नमः। ॐ ऋजस्वभावचित्ताय नमः। ॐ नित्यसुत्याय नमः। ॐ ऋकारमातृकावर्णरूपाय नमः। ॐ उज्ज्वलतेजसे नमः। ॐ वृक्षाधिनाथमित्राय नमः। ॐ पुष्कराक्षाय नमः। ॐ लुप्तदन्ताय नमः। ॐ शान्ताय नमः। ॐ कान्तिदाय नमः। ॐ घनाय नमः। ॐ कनत्कनकभूषाय नमः। ॐ खद्योताय नमः। ॐ लूणिताखिलदैत्याय नमः। ॐ सत्यानन्दस्वरूपिणे नमः। ॐ अपवर्गप्रदाय नमः। ॐ आर्तशरण्याय नमः। ॐ एकाकिने नमः। ॐ भगवते नमः। ॐ सृष्टिस्थित्यन्धकारिणे नमः। ॐ गुणात्मने नमः। ॐ घृणिभृते नमः। ॐ बृहते नमः। ॐ ब्रह्मणे नमः। ॐ ऐश्वर्यदाय नमः। ॐ शर्वाय नमः। ॐ हरिदश्वाय नमः। ॐ शौरये नमः। ॐ दशदिक्सम्प्रकाशाय नमः। ॐ भक्तवश्याय नमः। ॐ ओजस्कराय नमः। ॐ जयिने नमः। ॐ जगदानन्दहेतवे नमः। ॐ जन्ममृत्युजराव्याधिवर्जिताय नमः। ॐ औन्नत्यपदसञ्चाररथस्थाय नमः। ॐ असुरारये नमः। ॐ कमनीयाय नमः। ॐ अब्जवल्लभाय नमः। ॐ अन्तर्बहिः प्रकाशाय नमः। ॐ अचिन्त्याय नमः। ॐ आत्मरूपिणे नमः। ॐ अच्युताय नमः। ॐ अमरेशाय नमः। ॐ परस्मै ज्योतिषे नमः। ॐ अहस्कराय नमः। ॐ रवये नमः। ॐ हरये नमः। ॐ परमात्मने नमः। ॐ तरुणाय नमः। ॐ वरेण्याय नमः। ॐ ग्रहाणां पतये नमः। ॐ भास्कराय नमः। ॐ आदिमध्यान्तरहिताय नमः। ॐ सौख्यप्रदाय नमः। ॐ सकलजगतां पतये नमः। ॐ सूर्याय नमः। ॐ कवये नमः। ॐ नारायणाय नमः। ॐ परेशाय नमः। ॐ तेजोरूपाय नमः। ॐ श्रीं हिरण्यगर्भाय नमः। ॐ ह्रीं सम्पत्कराय नमः। ॐ ऐं इष्टार्थदाय नमः। ॐ अं सुप्रसन्नाय नमः। ॐ श्रीमते नमः। ॐ श्रेयसे नमः। ॐ भक्तकोटिसौख्यप्रदायिने नमः। ॐ निखिलागमवेद्याय नमः। ॐ नित्यानन्दाय नमः। ॐ सूर्याष्टोत्तरशतनामावलिः सम्पूर्णम्। सूर्याष्टोत्तरशतनामस्तोत्रम्। अरुणाय शरण्याय करुणारससिन्धवे असमानबलायार्त रक्षकाय नमो नमः। आदित्यायादिभूताय अखिलागमवेदिने अच्युतायाखिलज्ञाय अनन्ताय नमो नमः। इनाय विश्वरूपाय इज्यायेन्द्राय भानवे इन्दिरामन्दिराप्ताय वन्दनीयाय ते नमः। ईशाय सुप्रसन्नाय सुशीलाय सुवर्चसे वसुप्रदाय वसवे वासुदेवाय ते नमः। उज्ज्वलायोग्ररूपाय ऊर्ध्वगाय विवस्वते उद्यत्किरणजालाय हृषीकेशाय ते नमः। ऊर्जस्वलाय वीराय निर्जराय जयाय च ऊरुद्वयाभावरूपयुक्तसारथये नमः। ऋषिवन्द्याय रुङ्घन्त्रे ऋक्षचक्रचराय च ऋजुस्वभावचित्ताय नित्यस्तुत्याय ते नमः। ऋकारमातृकावर्णरूपायोज्ज्वलतेजसा ऋक्षाधिनाथमित्राय पुष्कराक्षाय ते नमः। लुप्तदन्ताय शान्ताय कान्तिदाय खनाय च कनत्कनकभूषाय खद्योदाय नमो नमः। लोलिताखिलदैत्याय सत्यानन्दस्वरूपिणे अपवर्गप्रदायार्थशरण्याय नमो नमः। एकाकिने भगवते सृष्टिस्थित्यन्तकारिणे गुणात्मने घृणिभृते बृहते ब्रह्मणे नमः। ऐश्वर्यदाय शर्वाय हरिदश्वाय शौरये दशदिक्सम्प्रकाशाय भक्तवश्याय ते नमः। ओजस्कराय जयिने जगदानन्दहेतवे जन्ममृत्युजराव्याधिवर्जिताय नमो नमः। औन्नत्यपदसञ्चार रथस्थायासुरारये कमनीयकरायाब्ज वल्लभाय नमो नमः। अन्तर्बहिःप्रकाशाय अचिन्त्यायात्मरूपिणे अच्युतायामरेशाय परस्मै ज्योतिषे नमः। अहस्कराय रवये हरये परमात्मने तरुणाय वरेण्याय ग्रहाणां पतये नमः। ॐ नमो भास्करायादिमध्यान्तरहिताय च सौख्यप्रदाय सकलजगतां पतये नमः। नमः सूर्याय कवये नमो नारायणाय च नमो नमः परेशाय तेजोरूपाय ते नमः। ॐ श्रीं हिरण्यगर्भाय ॐ ह्रीं सम्पत्कराय च। ॐ ऐं इष्टार्थदाय सुप्रसन्नाय ते नमः। श्रीमते श्रेयसे भक्तकोटिसौख्यप्रदायिने निखिलागमवेद्याय नित्यानन्दाय ते नमः। यो मानवसन्ततमर्कमर्चयन् पठेत् प्रभाते विमलेन चेतसा। इमानि नामानि च तस्य पुण्यम् आयुर्धनं धान्यमुपैति नित्यम्। इमं स्तवं देववरस्य कीर्तयेत् शृणोमि योग्यं सुमनः समाहितः। समुच्यते शोकदवाग्निसागरात् लभेत सर्वान् मनसो यतेप्सितान्। सूर्याष्टोत्तरशतनामावलिः। ॐ अरुणाय नमः। ॐ शरण्याय नमः। ॐ करुणारससिन्धवे नमः। ॐ असमानबलाय नमः। ॐ आर्तरक्षकाय नमः। ॐ आदित्याय नमः। ॐ आदिभूताय नमः। ॐ अखिलागमवेदिने नमः। ॐ अच्युताय नमः। ॐ अखिलज्ञाय नमः। ॐ अनन्ताय नमः। ॐ इनाय नमः। ॐ विश्वरूपाय नमः। ॐ इज्याय नमः। ॐ इन्द्राय नमः। ॐ भानवे नमः। ॐ इन्दिरामन्दिराप्ताय नमः। ॐ वन्दनीयाय नमः। ॐ ईशाय नमः। ॐ सुप्रसन्नाय नमः। ॐ सुशीलाय नमः। ॐ सुवर्चसे नमः। ॐ वसुप्रदाय नमः। ॐ वसभे नमः। ॐ वासुदेवाय नमः। ॐ उज्ज्वलाय नमः। ॐ उग्ररूपाय नमः। ॐ ऊर्ध्वगाय नमः। ॐ विवस्वते नमः। ॐ बुध्यते नमः। ॐ किरणजालाय नमः। ॐ हृषीकेशाय नमः। ॐ ऊर्जस्वलाय नमः। ॐ वीराय नमः। ॐ निर्जराय नमः। ॐ जयाय नमः। ॐ ऊरुद्वयाभावरूपयुक्तसारथये नमः। ॐ ऋषिवन्द्याय नमः। ॐ ऋग्घन्त्रे नमः। ॐ वृक्षचक्रचराय नमः। ॐ ऋजस्वभावचित्ताय नमः। ॐ नित्यसुत्याय नमः। ॐ ऋकारमातृकावर्णरूपाय नमः। ॐ उज्ज्वलतेजसे नमः। ॐ वृक्षाधिनाथमित्राय नमः। ॐ पुष्कराक्षाय नमः। ॐ लुप्तदन्ताय नमः। ॐ शान्ताय नमः। ॐ कान्तिदाय नमः। ॐ घनाय नमः। ॐ कनत्कनकभूषाय नमः। ॐ खद्योताय नमः। ॐ लूणिताखिलदैत्याय नमः। ॐ सत्यानन्दस्वरूपिणे नमः। ॐ अपवर्गप्रदाय नमः। ॐ आर्तशरण्याय नमः। ॐ एकाकिने नमः। ॐ भगवते नमः। ॐ सृष्टिस्थित्यन्धकारिणे नमः। ॐ गुणात्मने नमः। ॐ घृणिभृते नमः। ॐ बृहते नमः। ॐ ब्रह्मणे नमः। ॐ ऐश्वर्यदाय नमः। ॐ शर्वाय नमः। ॐ हरिदश्वाय नमः। ॐ शौरये नमः। ॐ दशदिक्सम्प्रकाशाय नमः। ॐ भक्तवश्याय नमः। ॐ ओजस्कराय नमः। ॐ जयिने नमः। ॐ जगदानन्दहेतवे नमः। ॐ जन्ममृत्युजराव्याधिवर्जिताय नमः। ॐ औन्नत्यपदसञ्चाररथस्थाय नमः। ॐ असुरारये नमः। ॐ कमनीयाय नमः। ॐ अब्जवल्लभाय नमः। ॐ अन्तर्बहिःप्रकाशाय नमः। ॐ अचिन्त्याय नमः। ॐ आत्मरूपिणे नमः। ॐ अच्युताय नमः। ॐ अमरेशाय नमः। ॐ परस्मै ज्योतिषे नमः। ॐ अहस्कराय नमः। ॐ रवये नमः। ॐ हरये नमः। ॐ परमात्मने नमः। ॐ तरुणाय नमः। ॐ वरेण्याय नमः। ॐ ग्रहाणां पतये नमः। ॐ भास्कराय नमः। ॐ आदिमध्यान्तरहिताय नमः। ॐ सौख्यप्रदाय नमः। ॐ सकलजगतां पतये नमः। ॐ सूर्याय नमः। ॐ कवये नमः। ॐ नारायणाय नमः। ॐ परेशाय नमः। ॐ तेजोरूपाय नमः। ॐ श्रीं हिरण्यगर्भाय नमः। ॐ ह्रीं सम्पत्कराय नमः। ॐ ऐं इष्टार्थदाय नमः। ॐ अं सुप्रसन्नाय नमः। ॐ श्रीमते नमः। ॐ श्रेयसे नमः। ॐ भक्तकोटिसौख्यप्रदायिने नमः। ॐ निखिलागमवेद्याय नमः। ॐ नित्यानन्दाय नमः। ॐ सूर्याष्टोत्तरशतनामावलिः सम्पूर्णम्। सूर्याष्टोत्तरशतनामस्तोत्रम्। अरुणाय शरण्याय करुणारससिन्धवे असमानबलायार्त रक्षकाय नमो नमः। आदित्यायादिभूताय अखिलागमवेदिने अच्युतायाखिलज्ञाय अनन्ताय नमो नमः। इनाय विश्वरूपाय इज्यायेन्द्राय भानवे इन्दिरामन्दिराप्ताय वन्दनीयाय ते नमः। ईशाय सुप्रसन्नाय सुशीलाय सुवर्चसे वसुप्रदाय वसवे वासुदेवाय ते नमः। उज्ज्वलायोग्ररूपाय ऊर्ध्वगाय विवस्वते उद्यत्किरणजालाय हृषीकेशाय ते नमः। ऊर्जस्वलाय वीराय निर्जराय जयाय च ऊरुद्वयाभावरूपयुक्तसारथये नमः। ऋषिवन्द्याय रुङ्घन्त्रे ऋक्षचक्रचराय च ऋजुस्वभावचित्ताय नित्यस्तुत्याय ते नमः। ऋकारमातृकावर्णरूपायोज्ज्वलतेजसा ऋक्षाधिनाथमित्राय पुष्कराक्षाय ते नमः। लुप्तदन्ताय शान्ताय कान्तिदाय खनाय च कनत्कनकभूषाय खद्योदाय नमो नमः। लोलिताखिलदैत्याय सत्यानन्दस्वरूपिणे अपवर्गप्रदायार्थशरण्याय नमो नमः। एकाकिने भगवते सृष्टिस्थित्यन्तकारिणे गुणात्मने घृणिभृते बृहते ब्रह्मणे नमः। ऐश्वर्यदाय शर्वाय हरिदश्वाय शौरये दशदिक्सम्प्रकाशाय भक्तवश्याय ते नमः। ओजस्कराय जयिने जगदानन्दहेतवे। जन्ममृत्युजराव्याधिवर्जिताय नमो नमः। औन्नत्यपदसञ्चार रथस्थायासुरारये कमनीयकरायाब्ज वल्लभाय नमो नमः। अन्तर्बहिःप्रकाशाय अचिन्त्यायात्मरूपिणे अच्युतायामरेशाय परस्मै ज्योतिषे नमः। अहस्कराय रवये हरये परमात्मने तरुणाय वरेण्याय ग्रहाणां पतये नमः। ॐ नमो भास्करायादिमध्यान्तरहिताय च सौख्यप्रदाय सकलजगतां पतये नमः। नमः सूर्याय कवये नमो नारायणाय च नमो नमः परेशाय तेजोरूपाय ते नमः। ॐ श्रीं हिरण्यगर्भाय ॐ ह्रीं सम्पत्कराय च ॐ ऐं इष्टार्थदाय सुप्रसन्नाय ते नमः। श्रीमते श्रेयसे भक्तकोटिसौख्यप्रदायिने निखिलागमवेद्याय नित्यानन्दाय ते नमः। यो मानवसन्ततमर्कमर्चयन् पठेत् प्रभाते विमलेन चेतसा इमानि नामानि च तस्य पुण्यम् आयुर्धनं धान्यमुपैति नित्यम्। इमं स्तवं देववरस्य कीर्तयेत् शृणोमि योग्यं सुमनः समाहितः। समुच्यते शोकदवाग्निसागरात् लभेत सर्वान् मनसो यतेप्सितान्। सूर्याष्टोत्तरशतनामावलिः। ॐ अरुणाय नमः। ॐ शरण्याय नमः। ॐ करुणारससिन्धवे नमः। ॐ असमानबलाय नमः। ॐ आर्तरक्षकाय नमः। ॐ आदित्याय नमः। ॐ आदिभूताय नमः। ॐ अखिलागमवेदिने नमः। ॐ अच्युताय नमः। ॐ अखिलज्ञाय नमः। ॐ अनन्ताय नमः। ॐ इनाय नमः। ॐ विश्वरूपाय नमः। ॐ इज्याय नमः। ॐ इन्द्राय नमः। ॐ भानवे नमः। ॐ इन्दिरामन्दिराप्ताय नमः। ॐ वन्दनीयाय नमः। ॐ ईशाय नमः। ॐ सुप्रसन्नाय नमः। ॐ सुशीलाय नमः। ॐ सुवर्चसे नमः। ॐ वसुप्रदाय नमः। ॐ वसभे नमः। ॐ वासुदेवाय नमः। ॐ उज्ज्वलाय नमः। ॐ उग्ररूपाय नमः। ॐ ऊर्ध्वगाय नमः। ॐ विवस्वते नमः। ॐ बुध्यते नमः। ॐ किरणजालाय नमः। ॐ हृषीकेशाय नमः। ॐ ऊर्जस्वलाय नमः। ॐ वीराय नमः। ॐ निर्जराय नमः। ॐ जयाय नमः। ॐ ऊरुद्वयाभावरूपयुक्तसारथये नमः। ॐ ऋषिवन्द्याय नमः। ॐ ऋग्घन्त्रे नमः। ॐ वृक्षचक्रचराय नमः। ॐ ऋजस्वभावचित्ताय नमः। ॐ नित्यसुत्याय नमः। ॐ ऋकारमातृकावर्णरूपाय नमः। ॐ उज्ज्वलतेजसे नमः। ॐ वृक्षाधिनाथमित्राय नमः। ॐ पुष्कराक्षाय नमः। ॐ लुप्तदन्ताय नमः। ॐ शान्ताय नमः। ॐ कान्तिदाय नमः। ॐ घनाय नमः। ॐ कनत्कनकभूषाय नमः। ॐ खद्योताय नमः। ॐ लूणिताखिलदैत्याय नमः। ॐ सत्यानन्दस्वरूपिणे नमः। ॐ अपवर्गप्रदाय नमः। ॐ आर्तशरण्याय नमः। ॐ एकाकिने नमः। ॐ भगवते नमः। ॐ सृष्टिस्थित्यन्धकारिणे नमः। ॐ गुणात्मने नमः। ॐ घृणिभृते नमः। ॐ बृहते नमः। ॐ ब्रह्मणे नमः। ॐ ऐश्वर्यदाय नमः। ॐ शर्वाय नमः। ॐ हरिदश्वाय नमः। ॐ शौरये नमः। ॐ दशदिक्सम्प्रकाशाय नमः। ॐ भक्तवश्याय नमः। ॐ ओजस्कराय नमः। ॐ जयिने नमः। ॐ जगदानन्दहेतवे नमः। ॐ जन्ममृत्युजराव्याधिवर्जिताय नमः। ॐ औन्नत्यपदसञ्चाररथस्थाय नमः। ॐ असुरारये नमः। ॐ कमनीयाय नमः। ॐ अब्जवल्लभाय नमः। ॐ अन्तर्बहिःप्रकाशाय नमः। ॐ अचिन्त्याय नमः। ॐ आत्मरूपिणे नमः। ॐ अच्युताय नमः। ॐ अमरेशाय नमः। ॐ परस्मै ज्योतिषे नमः। ॐ अहस्कराय नमः। ॐ रवये नमः। ॐ हरये नमः। ॐ परमात्मने नमः। ॐ तरुणाय नमः। ॐ वरेण्याय नमः। ॐ ग्रहाणां पतये नमः। ॐ भास्कराय नमः। ॐ आदिमध्यान्तरहिताय नमः। ॐ सौख्यप्रदाय नमः। ॐ सकलजगतां पतये नमः। ॐ सूर्याय नमः। ॐ कवये नमः। ॐ नारायणाय नमः। ॐ परेशाय नमः। ॐ तेजोरूपाय नमः। ॐ श्रीं हिरण्यगर्भाय नमः। ॐ ह्रीं सम्पत्कराय नमः। ॐ ऐं इष्टार्थदाय नमः। ॐ अं सुप्रसन्नाय नमः। ॐ श्रीमते नमः। ॐ श्रेयसे नमः। ॐ भक्तकोटिसौख्यप्रदायिने नमः। ॐ निखिलागमवेद्याय नमः। ॐ नित्यानन्दाय नमः। ॐ सूर्याष्टोत्तरशतनामावलिः सम्पूर्णम्। सूर्याष्टोत्तरशतनामस्तोत्रम्। अरुणाय शरण्याय करुणारससिन्धवे असमानबलायार्त रक्षकाय नमो नमः। आदित्यायादिभूताय अखिलागमवेदिने अच्युतायाखिलज्ञाय अनन्ताय नमो नमः। इनाय विश्वरूपाय इज्यायेन्द्राय भानवे इन्दिरामन्दिराप्ताय वन्दनीयाय ते नमः। ईशाय सुप्रसन्नाय सुशीलाय सुवर्चसे वसुप्रदाय वसवे वासुदेवाय ते नमः। उज्ज्वलायोग्ररूपाय ऊर्ध्वगाय विवस्वते उद्यत्किरणजालाय हृषीकेशाय ते नमः। ऊर्जस्वलाय वीराय निर्जराय जयाय च ऊरुद्वयाभावरूपयुक्तसारथये नमः। ऋषिवन्द्याय रुङ्घन्त्रे ऋक्षचक्रचराय च ऋजुस्वभावचित्ताय नित्यस्तुत्याय ते नमः। ऋकारमातृका वर्णरूपायोज्ज्वलतेजसा। ऋक्षाधिनाथमित्राय पुष्कराक्षाय ते नमः। लुप्तदन्ताय शान्ताय कान्तिदाय खनाय च। कनत्कनकभूषाय खद्योदाय नमो नमः। लोलिताखिलदैत्याय सत्यानन्दस्वरूपिणे। अपवर्गप्रदायार्थशरण्याय नमो नमः। एकाकिने भगवते सृष्टिस्थित्यन्तकारिणे। गुणात्मने घृणिभृते बृहते ब्रह्मणे नमः। ऐश्वर्यदाय शर्वाय हरिदश्वाय शौरये। दशदिक्सम्प्रकाशाय भक्तवश्याय ते नमः। ओजस्कराय जयिने जगदानन्दहेतवे। जन्ममृत्युजराव्याधिवर्जिताय नमो नमः। औन्नत्यपदसञ्चार रथस्थायासुरारये। कमनीयकरायाब्ज वल्लभाय नमो नमः। अन्तर्बहिःप्रकाशाय अचिन्त्यायात्मरूपिणे। अच्युतायामरेशाय परस्मै ज्योतिषे नमः। अहस्कराय रवये हरये परमात्मने। तरुणाय वरेण्याय ग्रहाणां पतये नमः। ॐ नमो भास्करायादिमध्यान्तरहिताय च। सौख्यप्रदाय सकलजगतां पतये नमः। नमः सूर्याय कवये नमो नारायणाय च। नमो नमः परेशाय तेजोरूपाय ते नमः। ॐ श्रीं हिरण्यगर्भाय ॐ ह्रीं सम्पत्कराय च। ॐ ऐं इष्टार्थदाय सुप्रसन्नाय ते नमः। श्रीमते श्रेयसे भक्तकोटिसौख्यप्रदायिने। निखिलागमवेद्याय नित्यानन्दाय ते नमः। यो मानवसन्ततमर्कमर्चयन् पठेत् प्रभाते विमलेन चेतसा। इमानि नामानि च तस्य पुण्यम् आयुर्धनं धान्यमुपैति नित्यम्। दिमं स्तवं देववरस्य कीर्तयेत् शृणोमि योग्यं सुमनः समाहितः। समुच्यते शोकदवाग्निसागरात् लभेत सर्वान् मनसो यतेप्सितान्।